पुत्र का शत्रु और कर्ज दोनों स्वाहा। जी हां भक्तों, क्योंकि मंगलदेव का ये मंत्र आपके जीवन से सभी ग्रहों को दूर करके खुशियों से परिपूर्ण कर देंगे। भक्तों, अगर आप किसी शत्रु से भयभीत रहते हैं, आपके पुत्र के पीछे कोई शत्रु हाथ धोकर पड़ा हो, आपका पूरा परिवार कर्ज में डूबा हो, कर्ज के कारण आप बहुत दुखी रहते हो, या आप पुत्र प्राप्ति की चाहत रखते हैं, या फिर जो भी आपका संतान है उसको सद्बुद्धि प्राप्त होने के साथ साथ सभी प्रकार के संकटों से मुक्त रखना चाहते हैं, तो आप मंगलदेव और हनुमान जी का ध्यान करते हुए अपनी और अपने पुत्र के सभी संकट दूर करने के साथ साथ सभी मनोकामना पूर्ण होने की विनती मंगलदेव और हनुमान जी से करते हुए मंत्र उच्चारण को पूरा 108 बार सुने। आपके सभी संकटों को दूर होते देर नहीं लगेगी। भक्तों, धरणी गर्भ संभूतं विद्युत्कांते शमप्रभं कुमारं शक्तिहर्तं च मंगलं प्रणमाम्यहं। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता। ऋणदारिद्र्य दुःखेन शत्रूणां च भयाततः। धरणी गर्भ संभूतं विद्युत्कांते शमप्रभं कुमारं शक्तिहर्तं च मंगलं प्रणमाम्यहं। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता। ऋणदारिद्र्य दुःखेन शत्रूणां च भयाततः। धरणी गर्भ संभूतं विद्युत्कांते शमप्रभं कुमारं शक्तिहर्तं च मंगलं प्रणमाम्यहं। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता। ऋणदारिद्र्य दुःखेन शत्रूणां च भयाततः। धरणी गर्भ संभूतं विद्युत्कांते शमप्रभं कुमारं शक्तिहर्तं च मंगलं प्रणमाम्यहं। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता। ऋणदारिद्र्य दुःखेन शत्रूणां च भयाततः। धरणी गर्भ संभूतं विद्युत्कांते शमप्रभं कुमारं शक्तिहर्तं च मंगलं प्रणमाम्यहं। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता। ऋणदारिद्र्य दुःखेन शत्रूणां च भयाततः। धरणी गर्भ संभूतं विद्युत्कांते शमप्रभं कुमारं शक्तिहर्तं च मंगलं प्रणमाम्यहं। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता। ऋणदारिद्र्य दुःखेन शत्रूणां च भयाततः। धरणी गर्भ संभूतं विद्युत्कांते शमप्रभं कुमारं शक्तिहर्तं च मंगलं प्रणमाम्यहं। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता। ऋणदारिद्र्य दुःखेन शत्रूणां च भयाततः। धरणी गर्भ संभूतं विद्युत्कांते शमप्रभं कुमारं शक्तिहर्तं च मंगलं प्रणमाम्यहं। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता। ऋणदारिद्र्य दुःखेन शत्रूणां च भयाततः। धरणी गर्भ संभूतं विद्युत्कांते शमप्रभं कुमारं शक्तिहर्तं च मंगलं प्रणमाम्यहं। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता। ऋणदारिद्र्य दुःखेन शत्रूणां च भयाततः। धरणी गर्भ संभूतं विद्युत्कांते शमप्रभं कुमारं शक्तिहर्तं च मंगलं प्रणमाम्यहं। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता। ऋणदारिद्र्य दुःखेन शत्रूणां च भयाततः। धरणी गर्भ संभूतं विद्युत्कांते शमप्रभं कुमारं शक्तिहर्तं च मंगलं प्रणमाम्यहं। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता। ऋणदारिद्र्य दुःखेन शत्रूणां च भयाततः। धरणी गर्भ संभूतं विद्युत्कांते शमप्रभं कुमारं शक्तिहर्तं च मंगलं प्रणमाम्यहं। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता। ऋणदारिद्र्य दुःखेन शत्रूणां च भयाततः। धरणी गर्भ संभूतं विद्युत्कांते शमप्रभं कुमारं शक्तिहर्तं च मंगलं प्रणमाम्यहं।
पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम्
पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम्
पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहर्तं च मङ्गलं प्रणमाम्यहम् पुत्रान् देहि धनं देहि त्वामस्मि शरणं गता ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः